Chapter 12, Sloka 16. अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यतः उदासीनो गतव्यतः उदासीनो गतव्यतः अनपेक्षः शुचिर्दक्षः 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 उदासीनो गतव्यतः सर्वारंभ परित्यागी सर्वारंभ परित्यागी सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः यो मद्भक्तः स मे प्रियः सर्वारंभ परित्यागी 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 यो मद्भक्तः स मे प्रियः अनपेक्षः शुचिर्दक्षः उदासीनो गतव्यतः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.